तत्र गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ 31 श्रीभगवानुवाच कर्मणा दैवनेत्रेण जन्तोर्देहोपपत्तये स्त्रियाः प्रविष्ट उदरं पुंसो रेतः कनाश्रयः कललं त्वेकरात्रेण पञ्चरात्रेण बुद्बुदं दशाकेन तु कर्कन्दुः पेष्यण्डं वा ततः परं मासेन तु शिरोद्वाभ्यां बाह्यङ्घ्र्यादियङ्गविग्रहः न कलो मास्ति चर्माणि लिङ्गचित्रोद्भवस्त्रिभिः चतुर्भिर्धातव सप्त पञ्चभिः क्षुत्रुडुद्भवः षड्भिर्जरायुणा वीतः कुक्षौ भ्राम्यति दक्षिणे मातुर्जग्दान्नपानाद्यैः ये दद्धातुरसम्मते शेते विन्मूत्रयोर्घर्ते स जन्तोर्जन्तु सम्भवे कृमिभिः क्षत सर्वाङ्गः सौकुमार्यात् प्रतिक्षणं मूर्छामाप्नोत्युरुक्लेशः रत्यैः क्षुधितैर्मुहुः कटुतीक्ष्णोष्णलवण रूक्षाम्लादिभिरुल्बणैः मातृभुक्तैर्वुपस्पृष्टः सर्वाङ्गोत्थितवेदनः उल्भेन संवृतस्तस्मिन् अन्त्रैश्च बहिरावृतः आस्ते कृत्वा शिरः कुक्षौ भुग्नपृष्ठशिरोधरः अकल्पः स्वाङ्गचेष्टायां शकुन्त इव पञ्जरे तत्र लब्धस्मृतिर्दैवात् कर्म जन्म शतोद्भवं स्मरन् दीर्घम् अनुच्छ्वासं शर्म किं नाम विन्दते आरभ्य सप्तमान्मासात् लब्धबोधोऽपि वेपितः नैकत्रास्ते सूतिवातैः विष्टा भूरिव सोदरः नातमान ऋषिर्भीतः सप्तभद्रिः कृताञ्जलिः स्तुवीत तं विक्लवया वाचा येनोदरे अर्पितः जन्तुरुवाच तस्योपसन्नमवितुं जगदिच्छयात् नानातनोर्भुवि चलच्चरणारविन्दं सोऽहं व्रजामि शरणं यकुतो भयं मे येनेदृशी गतिरधर्ष्य ततोऽनुरूपां यस्वत्र बद्ध इव कर्मभिरावृतात्मा भूतेन्द्रियाशयमयीम् अवलभ्य मायाम् आस्ते विशुद्धमविकारमखण्डबोधम् आतप्यमान हृदये वसितं नमामि यः पञ्चभूतरचिते रहितः शरीरे चन्नो यतेन्द्रियगुणार्थचिदात्मकोऽहं तेनाविकुण्ठमहिमानमृषिं तमेनं वन्दे परं प्रकृतिपुरुषयोः पुमांसं यन्माययोर्गुणकर्मनिबन्धनेऽस्मिन् सांसारिके पतिचरं सदभिश्रमेण नष्टस्मृतिः पुनरयं प्रवृणीत लोकं युक्त्या कया महदनुग्रहमन्तरेण ज्ञानं यदेतददधात् कथमः स देवः त्रैकालिकं स्थिरचरेष्वनुवर्तितांशः तं जीवकर्म पदवीमनुवर्तमानाः तापत्रयोपशमनाय वयं भजेम देयन्यदेहविवरे जठराग्निनासृग विन्मूत्रकोपपतितो भृशतप्तदेहः इच्छन्नितो विवसितुं गणयन् स्वमासान् निर्वास्यते कृपणधीर्भगवन् गतानो येनेदृशीं गतिमसौ दशमास्य ईश सङ्ग्राहितः पुरुदयेन भवादृशेन स्वेनैव तुष्यत् कृतेन स दीननाथः
को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात् पश्यत्ययं दिशनया ननु सप्तभद्रिः शारीरके दमशरीर्यपरस्वदेहे यत्सृष्ट्या तमगं पुरुषं पुराणं पश्ये बहिर्हृदि च चैत्यमिव प्रतीतं सोगं वसन्नपि विभो बहु दुःखवासं गर्भाननिर्जिगमिषे बहिरन्धकूपे यत्रोपयातमुपसर्पति देवमाया मिथ्यामतिर्यधनु संसृतिचक्रमेतत् तस्मादगं विगतविक्लव उद्धरिष्य आत्मानमाशु तमसस्तुरुतात्मनैव भूयो यथा व्यसनं एतदनीकरन्ध्रं मामे भविष्यदुपसादित विष्णुपादः। कपिल उवाच एवं कृतमतिर्गर्भे दशमास्यस्तुवन् ऋषिः सद्यः क्षिपत्यवाचीनं प्रसूत्यै सूतिमारुतः तेनावसृष्टः सहसा कृत्वा वाक्षिरातुरः विनिष्क्रामति कृच्छ्रेण निरुच्छ्वासो हत स्मृतिः पतितो भुव्यशृङ्मूत्रे विष्टा भूर्यिव चेष्टते रोरूयति गते ज्ञाने विपरीतां गतिं गतः परच्छन्दं न विदुषा पुष्यमाणो जनेन सह अनभिप्रेतमापन्नः प्रत्याख्यातुमनीश्वरः शायितो शुचिपर्यङ्के जन्तुस्वेदजदूषिते नेषः कण्डूयलिङ्गानाम् आसनोत्थानचेष्टने तुदन्त्यामत्वचं दंशां मशकामत्कुनादयः रुदन्तं विगतज्ञानं कृमयः कृमिकं यथा इत्येवं शैशवं भुक्त्वा दुःखं पौकण्डम् एव च अलब्धाभीप्सितो ज्ञानाद् युद्धमन्युषु चार्पितः सह देहेन मानेन वर्धमानेन मन्युना करोति विग्रहं कामी कामेष्वन्ताय चात्मनः भूतैः पञ्चभिरारब्धे देहे देहि अबुधो सकृते अहं ममेत्यसद्ग्राहः करोति कुमतिर्मतिम् तदर्थं कुरुते कर्म यद्बद्धो याति संसृतिं यो नु याति तदद् क्लेशम् अविद्या कर्म बन्धनः यद्यसद्भिः पति पुनः शिष्णोदर कृतोद्यमैः आस्थितो रमते जन्तुः तमो विशति पूर्ववत् सत्यं शौचं दया मौनं बुद्धिश्रीर्ह्रीर्यशः क्षमा शमोदमो बहश्चेति यत्सङ्गाद्याति संक्षयम् तेष्वशान्तेषु मूढेषु खण्डितात्मस्वसाधुषु सङ्गं न कुर्याच्चोच्येषु योषित् क्रीडां मृगेषु च न तथास्य भवेन्मोहो बन्धश्चान्यप्रसङ्गतः योषित् सङ्गाद्यथा पुंसो यथा तत्सङ्गि सङ्गतः प्रजापति स्वां दुहितरं दृष्ट्वा तद्रूपदर्शितः रोहिद्भूतां सोन्वधावधे ऋक्षरूपी हतत्रपः तत्सृष्टेषु ओन्वखण्डितधिपुमान् ऋषिं नारायणमृते योषिन्मय्येह मायया बलं मे पश्य मायायाः श्रीमय्या जयिनो दिशां या करोति पदाक्रान्तान् भ्रूविजृम्भेन केवलम् सङ्गं न कुर्यात् प्रमदासु जातो योगस्य पारं परमारुरुक्षः
मत्सेवया प्रतिलब्धात्मलाभो वदन्ति या निरयद्वारमस्य योपयाति शनैर्माया योषिद्देव विनिर्मिता तां ईक्षेतात्मनो मृत्युं तृणैः कूपमिवावृतं या मन्यते पतिं मोहान्मन्मायां वृषभायतीं स्त्रीत्वं स्त्रीसङ्गतः प्राप्तो वित्तापत्यगृहप्रदं तामात्मनो विजानीयात् पत्यपत्यगृहात्मकं दैवोपसादितं मृत्युं मृगयोर्गायनं यथा देहेन जीवभूतेन लोकात् लोकमनुव्रजन् भुञ्जान एव कर्माणि करोत्यविरतं पुमान् जीवो यस्यानुगो देहो भूतेन्द्रियमनोमयः तन्निरोधोऽस्य मरणम् आविर्भावस्तु सम्भवः द्रव्योपलब्धिस्थानस्य द्रव्येक्षायोग्यता यथा तत्पञ्चत्वम् अहं मानाद् उत्पत्तिर्द्रव्यदर्शनम् यथा क्षणोर्द्रव्यावयव दर्शनायोग्यता यथा तदेव चक्षुषो द्रष्टुः द्रष्टृत्वा योग्यतानयोः तस्मान्न कार्यसन्ध्रासो न कार्पण्यं न संभ्रमः बुद्ध्वा जीवगतिं धीरो मुक्तसङ्गश्चरेदिह सम्यक् दर्शनया बुद्ध्या योगवैराग्ययुक्तया माया विरचिते लोके चरेण्यस्य कलेवरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्याने जीवगतिर्नाम 31 सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।